पञ्चमः पाठः सर्वे भवन्तु सुखिनः। यत्र विश्वं भवत्येकनीडम् इति चिन्ता अन्योन्याश्रितजीविते अनिवार्यमेव। वृक्षलतादीन् पक्षिमृगादीन् च प्रति कस्याश्चित् बालिकायाः स्नेहः कथमिति पश्यामः। लता पञ्चमकक्ष्यायां पठति। तस्याः गृहस्य पुरतः एकः वटवृक्षः अस्ति। तस्मिन् वृक्षे बहवः पक्षिणः शाबकाश्च निवसन्ति। लता प्रतिदिनं तेभ्यः भक्षणं ददाति, किन्तु केचन तं वटवृक्षं कर्तयन्ति इति ज्ञात्वा सा अतीव खिन्ना जाता। वार्तामिमाम् अध्यापकाय निवेदयितुं सा तस्य गृहं गच्छति। लता: नमस्ते महोदय, सुप्रभातम्। अध्यापकः: नमस्ते लते, सुप्रभातम्। आगच्छतु, उपविशतु। किं दुःखिता लक्ष्यते? लता: महाशय, सर्वे भूमेः स्वामिनः इति भवता पाठितं किल? अध्यापकः: आम्, तत् सत्यमेव। सर्वे भूमेः स्वामिनः एव। लता: तर्हि अस्याः समस्यायाः परिहारं वदतु। अध्यापकः: का समस्या? लता: मम गृहस्य पुरतः एकः वटवृक्षः अस्ति। तत्र बहवः पक्षिणः शाबकाश्च निवसन्ति। वयं तेभ्यः प्रतिदिनं भक्षणं यच्छामः। अध्यापकः: उत्तमम्। लता: किन्तु तं पादपं छेत्तुं तस्य स्वामी निश्चयम् अकरोत्, येन केनापि मार्गेण तन्निवारयेत्। अध्यापकः: तव सहजीविस्नेहः महत्तर एव। वत्से, अभिनन्दनानि। तस्य रक्षणार्थं वयं परिश्रमं कुर्मः। चिन्तया अलम्। लता: महान् सन्तोषः, धन्यवादः। अध्यापकः: शुभमस्तु, पुनर्मिलावः।